श्रीमद्वाल्मीकि रामायणम् उत्तरकाण्डं प्रथमसर्गः प्राप्तराज्यस्य रामस्य राक्षसानां वधे कृते आजग्मुः मुनयः सर्वे राघवं प्रतिबन्धितुं कौशिकः तदवक्रीतः गाग्यः गालवयेव च कण्वः मेधातिथेः पुत्रः पूर्वस्यां दिशि ये श्रिताः स्वस्ति आत्रेयश्च भगवान् नमुचिः प्रमुचिः तथा अगस्त्यः अत्रिश्च भगवान् सुमुखः विमुखः तथा आजग्मुः ते सह अगस्त्या ये श्रिता दक्षिणां दिशं नृशङ्गो कवशः दौम्यः कौशेयश्च महान् ऋषिः ते अपि अजग्मुः स शिष्याः वै ये श्रिताः पश्चिमां दिशं वसिष्ठः कश्यपः अथ अत्रिः विश्वामित्रः स गौतमः जमदग्निः भरद्वाजः ते अपि सप्त ऋषयः तथा उदीच्यां दिशि सप्त एते नित्यमेव निवासिनः सम्प्राप्य एते महात्मानः राघवस्य निवेशनं विष्टिताः प्रतिहारार्थं हुताशन समप्रभाः वेदाङ्गविदुषः नानाशास्त्रविशारदाः द्वास्तं प्रोवाच धर्मात्मा अगस्त्यः मुनिसत्तमः निवेद्यतां दाशरथेः ऋषयः वयमागताः प्रतिहारः ततः तूर्णम् अगस्त्यवचनात् धृतं समीपं राघवस्य आशु प्रविवेश महात्मनः नय इंगितज्ञः सद्वृत्तः दक्षः धैर्यसमन्वितः स रामं दृश्य सहसा पूर्णचन्द्रसमद्युतिम् अगस्त्यं कथयामास सम्प्राप्तं ऋषिसत्तमं श्रुत्वा प्राप्तान् मुनींस्तांस्तु बालसूर्यसमप्रभान् प्रत्युवाच ततोद्वास्तं प्रवेशे यथा सुखं दृष्ट्वा प्राप्तान् मुनींस्तांस्तु प्रत्युत्थाय कृत अंजलिः पाद्य अर्घ्य आदिभिः च आनर्च गां निवेद्य च सादरं रामः अभिवाद्य प्रयतः आसनानि आदिदेशः तेषु काञ्चन चित्रेषु महत्सु च वरेषु च कुश अन्तर्दान दत्तेषु मृगचर्मयुतेषु च यथा अर्हम् उपविष्टाः ते आसनेषु ऋषिपुङ्गवाः रामेण कुशलं पृष्टाः स शिष्याः स पुरोगमाः महर्ष्यः वेदविदः रामं वचनमब्रुवन् कुशलं नः महाबाहो सर्वत्र रघुनन्दन त्वां तु दृष्ट्या कुशलिनं पश्यामः हतशात्रवं दृष्ट्या त्वया हतः राजन् रावणः लोकरावणः न हि भारः स ते राम रावणः पुत्रपौत्रवान् स धनुः त्वं हि लोकान् स्त्रीन् विजयेता न संशयः दृष्ट्या त्वया हतो राम रावणः राक्षसेश्वरः दृष्ट्या विजयिनं त्वाम् अद्य पश्यामः सह सीतया लक्ष्मणेन च धर्मात्मन् भ्रात्रा त्वद्हितकारिणा मातृभिः भ्रातृसहितं पश्यामः अद्य वयं नृप दृष्ट्या प्रहस्तः विकटः विरूपाक्षः महोदरः अकम्पनश्च दुर्दर्शः निगताः ते निशाचराः यस्य प्रमाणात् विपुलं प्रमाणं न इह विद्यते दृष्ट्या ते समरे राम कुम्भकर्णः निपातितः त्रिशिराश्च अधिकायश्च देवान्तक नरान्तकौ दृष्ट्या ते निगता राम महावीर्या निशाचराः कुम्भश्चैव निकुम्भश्च राक्षसौ भीमदर्शनौ दृष्ट्या तौ निगतौ राम कुम्भकर्णसुतौ मृदे युद्धोन्मत्तश्च मत्तश्च कालान्तक यमोपमो यज्ञकोपश्च बलवान् धूम्राक्षः नाम राक्षसः कुर्वन्तः कथनं घोरं एते अस्त्रपारगाः अन्तकप्रतिमैः बाणैः दृष्ट्या विनिहिताः त्वया दृष्ट्या त्वं राक्षसेन्द्रेण द्वन्द्वयुद्धम् उपागतः देवतानाम् अवध्येन विजयं प्राप्तवानसि सङ्केतस्य न किञ्चित् रावणस्य पराभवः द्वन्द्वयुद्धम् अनुप्राप्तः दृष्ट्या ते रावणिः हतः दृष्ट्या तस्य महाबाहो कालस्य एव अभिधावतः मुक्तः सुररिपोः वीर प्राप्तश्च विजयः त्वया अभिनन्दाम ते सर्वे संश्रुत्य इन्द्रजितः वधम् अवध्यः सर्वभूतानां महामायाधरो युधि विस्मयस्तु एष च अस्माकं तं श्रुत्वा इन्द्रजितं हतम् एते च अन्ये च बहवः राक्षसाः कामरूपिणः दृष्ट्या त्वया हता वीराः रघूणां कुलवर्धन दत्त्वा पुण्यम् इमां वीर
पुण्याम् इमां वीर सौम्याम् अभयदक्षिणां दृष्ट्या वर्धसि काकुत्स्थ जयेन अमित्रकर्षण श्रुत्वा तु वचनं तेषां मुनीनां भावितात्मनां विस्मयं परमं गत्वा रामः प्राञ्जलिः अब्रवीत् भगवन्तः कुम्भकर्णं रावणं च निशाचरम् अधिक्रम्य महावीर्यौ किं प्रशंसत रावणीं महोदरं प्रहस्तं च विरूपाक्षं च राक्षसं मत्तोन्मत्तौ च दुर्दर्शौ देवान्तक नरान्तकौ अतिक्रम्य महावीरान् किं प्रशंसत रावणीम् अधिकायं क्षेत्री शिरसं धूम्राक्षं च निशाचरम् अतिक्रम्य महावीर्यान् किं प्रशंसत रावणीं कीदृशः वै प्रभावो अस्य किं बलं कः पराक्रमः केन वा कारणेन एष रावणात् अतिरिच्यते शक्यं यदि मया श्रोतुं न खलु आज्ञापयामि वः यदि गुह्यं न चेत् वक्तुं श्रोतुमिच्छामि कथ्यता शक्रो अपि विजितः तेन कथं लब्धवरश्च सः कथं च बलवान् पुत्रः न पिता तस्य रावणः कथं पितुः चापि अधिकः महा आहवे शक्रस्य जेता हि कथं स राक्षसः वरांश्च लब्ध्वा कथयस्व मे अद्य पाप्रच्छतश्च अस्य मुनीन्द्र सर्वम् इत्याशि श्रीमद्रामायणे वाल्मीकि आदिकाव्ये उत्तरकाण्डे प्रथमसर्गः सीतारामाभ्यां नमः द्वितीयसर्गः तस्य तद्वचनं श्रुत्वा राघवस्य महात्मनः कुम्भयोनिः महातेजा वाक्यम् एतदुवाचः शृणु राम तथा वृत्तं तस्य तेजोबलं महत् जगानशत्रून् येन असौ न च वध्यः स शत्रुभिः तावत् ते रावणस्य इदं कुलं जन्म च राघव वरप्रदानं च तथा तस्मै दत्तं ब्रवीमि ते पुरा कृतयुगे राम प्रजापतिः सुतः प्रभुः पुलस्त्यः नाम ब्रह्मर्षिः साक्षादिव पितामहः न अनुकीर्त्यानुगुणाः तस्य धर्मतः शीलतः तथा प्रजापतेः पुत्र इति वक्तुं शक्यं न हि नामतः प्रजापतिसुतत्वेन देवानां वल्लभः हि सः इष्टः सर्वस्य लोकस्य गुणैः शुभ्रैः महामतिः स तु धर्मप्रसङ्गेन मेरोः पार्श्वे महागिरेः तृणबन्धु आश्रमं गत्वा अपि अवसन् मुनिपुङ्गवः तपस्तेपे च धर्मात्मा स्वाध्याय नियत इन्द्रियः गत्वा आश्रमपदं तस्य विघ्नं कुर्वन्ति कन्यकाः ऋषिपन्नगनकन्याश्च राजर्षितनयाश्च याः क्रीडन्त्यः अप्सरसः चैव तं देशम् उपपेदिरे सर्वऋतुषु उपभोग्यत्वात् रम्यत्वात् काननस्य च नित्यशः ताः तु तं देशं गत्वा क्रीडन्ति कन्यकाः देशस्य रमणीयत्वात् पुलस्त्यः यत्र स द्विजः गायन्त्यः वादयन्त्यश्च लसन्त्यन्त्यः लासयन्त्यः तथैव च मुनेः तपस्विनः तस्य विघ्नं चक्रुः अनिन्दिताः अतरुष्टः महातेजा व्याजहार महामुनिः या मे दर्शनम् आगच्छेत् सा गर्भं धारयिष्यति तास्तु सर्वाः प्रतिश्रुत्य तस्य वाक्यमहात्मनः ब्रह्मशापभयात् भीताः तं देशं न उपचक्रमुः तृणबिन्दोः तु राजर्षेः तनया न शृणोति तत् गत्वा आश्रमपदं तत्र विचचारसु निर्भया न च अपश्यच्च सा तत्र काञ्चित् अभ्यागतां सखीं तस्मिन् काले महातेजा प्राजापत्यः महान् ऋषिः स्वाध्यायम् अकरोत् तत्र तपसा भावितः स्वयं सा तु वेदश्रुतिं श्रुत्वा दृष्ट्वा वै तपसो निधिम् अभवत् पाण्डुदेहा सा सुव्यञ्जितशरीरजा बभूव समुद्विग्ना दृष्ट्वा तद्दोषमात्मनः इदं मे किं तु इति ज्ञात्वा पितुर्गत्वा आश्रमे अत स्थिता तां तु दृष्ट्वा तथा अभूतां तृणबिन्दुः अत अब्रवीत् किं त्वम् एतत् असदृशं धारयसि आत्मनः वपुः सा तु कृत्वा अञ्जलिं दीना कन्या उवाच तपोधनं न जाने कारणं तात येन मे रूपम् ईदृशं किन्तु पूर्वं गतास्मि एका महर्षेः भावितात्मनः पुलस्त्यस्य आश्रमं दिव्यम् अन्वेष्टुं स्वसखीजनं न च पश्यामि अहं तत्र काञ्चित् अभ्यागतां सखीं रूपस्य तु विपर्यासं दृष्ट्वा त्रासातिक आगता तृणबिन्दुः तु राजर्षिः तपसा द्योतितप्रभः ध्यानं विवेश तच्चापि अपश्यत् ऋषिकर्मजं स तु विज्ञाय तं शापं महर्षेः भावितात्मनः गृहीत्वा तनयां गत्वा पुलस्त्यम् इदम् अब्रवीत् भगवन् तनया मे त्वं गुणैः स्वैः एव भूषितां भिक्षां प्रतिगृहाण इमां महर्षे स्वयम् उद्यतां तपश्चरणयुक्तस्य श्राम्यमाणेः
इन्द्रियस्य ते शुश्रूषणपरा नित्यं भविष्यति न संशयः। तं ब्रुवाणं तु तद्वाक्यं राजर्षिं धार्मिकं तदा जिगृक्षुः अब्रवीत कन्यां बाढम् इत्येव स द्विजः। दत्त्वा तु तनयां राजा स्वम् आश्रमपदं गतः। सापि तत्रावसत्कन्या तोषयन्ती पतिं गुणैः। तस्याः तु शीलवृत्ताभ्यां तुतोष मुनिपुङ्गवः प्रीतः। स तु महातेजा वाक्यमेतदुवाचः। परितिष्ठो अस्मि शुश्रोणे गुणानां सम्पदाभृशं। तस्माद्देवी ददामि अद्य पुत्रम् आत्मसमं तव। उभयोः वंशकर्तारं पौलस्त्य इति विश्रुतं। यस्मात् तु विश्रुतः वेदः त्वया इह अद्ययतः मम। तस्मात् स विश्रवा नाम भविष्यति न संशयः। एवमुक्ता तु सा देवी प्रहर्षेण अन्तरात्मना अचिरेण एव कालेन असूत विश्रवसंसुतं। त्रिषु लोकेषु विख्यातं यशो धर्मसमन्वितं। श्रुतिमान् समदर्शी च व्रत आचाररतः तथा पितेव तपसा युक्तः हि अभवत् विश्रवा मुनिः। इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये उत्तरकाण्डे द्वितीयसर्गः। सीतारामाभ्यां नमः। तृतीयसर्गः। अतः पुत्रः पुलस्त्यस्य विश्रवा मुनिपुङ्गवः अचिरेण एव कालेन पितेव तपसि स्थितः। सत्यवान् शीलवान् दान्तः स्वाध्यायनिरतः शुचिः सर्वभोगेषु असंसक्तः नित्यं धर्मपरायणः। ज्ञात्वा तस्य तु तद्वृत्तं भरद्वाजः महामुनिः ददौ विश्रवसे भार्यां स्वसुतां देववर्णिनीं। प्रतिगृह्य तु धर्मेण भरद्वाजसुतां तदा प्रजा अन्वेषिकया बुद्ध्या श्रेयः हि अस्य विचिन्तयन् मुदा परमयां युक्तः विश्रवा मुनिपुङ्गवः। स तस्यां वीर्यसम्पन्नम् अपत्यं परम अद्भुतं जनयामास धर्मज्ञः सर्वैः ब्रह्मगुणैः वृतं। तस्मिन् जाते तु संपृष्टः स बभूव पितामहः। दृष्ट्वा श्रेयस्करीं बुद्धिं धनाध्यक्षः भविष्यति नाम च अस्य अकरोत् प्रीतः सार्धं देवर्षिभिः तथा। यस्माद् विश्रवसः अपत्यं सादृश्याद् विश्रवा इव तस्माद् वैश्रवणो नाम भविष्यति एष विश्रुतः। स तु वैश्रवणः तत्र तपोवनगतः तदा अवर्धत आहुतिहुतः महातेजायत अनलः। तस्य आश्रमपदस्तस्य बुद्धिः जज्ञे महात्मनः। चरिष्ये परमं धर्मं धर्मो हि परमागतिः। स तु वर्षसहस्राणि तपस्तप्त्वा महावने यन्त्रितः नियमैः उग्रैः चकार सुमहत्तपः। पूर्णे वर्षसहस्रान्ते तं विधिम् अकल्पयत्। जलाशी मारुत आहारः निराहारः तथैव च। एवं वर्षसहस्राणि जग्मुः तानि एकवर्षवत्। अतः प्रीतः महातेजा स इन्द्रैः सुरगणैः सह गत्वा तस्य आश्रमपदं ब्रह्मा इदं वाक्यमब्रवीत्। परितिष्ठो अस्मि ते वत्स कर्मणा अनेन सुव्रत। वरं वृणीष्व भद्रं ते वरार्हः त्वं महामते। अथ अब्रवीद् वैश्रवणः पितामहमुपस्थितं भगवन् लोकपालत्वम् इच्छेयं लोकरक्षणम्। अथ अब्रवीद् वैश्रवणं परितुष्टेन चेतसा ब्रह्मा सुरगणैः सार्धं बाढम् इत्येव हृष्टवत्। अहं वै लोकपालानां चतुर्थ स्रष्टुम् उद्यतः। यम इन्द्र वरुणानां च पदं यत् तव च ईप्सितं तद्गच्छ बत धर्मज्ञ निधीशत्वम् अवाप्नुहि। शक्र अम्बुपयानां च चतुर्थः त्वं भविष्यसि। एतच्च पुष्पकं नाम विमानं सूर्यसन्निभं। प्रतिगृणीष्व यानार्थं त्रिदशैः समतां व्रज। स्वस्ति ते अस्तु गमिष्यामः सर्व एव यथागतं। कृतकृत्याः वयं तात दत्त्वा तव वरद्वयम्। इत्युक्त्वा स गतः ब्रह्मा स्वस्थानं त्रिदशैः सह। गतेषु ब्रह्मपूर्वेषु देवेषु अथ नभस्थलं। धनेशः पितरं प्राह प्राञ्जलिः प्रयतात्मवान्। भगवान् लब्धवान् अस्मि वरमिष्टं पितामहात् निवासनं न मे देवः विददे स प्रजापतिः। तं पश्य भगवान् कञ्चित् निवासं साधु मे प्रभो न च पीडा भवेद्यत्र प्राणिनः यस्य कस्यचित्। एवमुक्तस्तु पुत्रेण विश्रवा मुनिपुङ्गवः वचनं प्राह धर्मज्ञः श्रूयतामिति सप्तमः। दक्षिणस्य उददेः तीरे त्रिकूटो नाम पर्वतः। तस्य अग्रे तु विशाला सा महेन्द्रस्य पुरी यथा लङ्का नाम पुरी रम्या निर्मिता विश्वकर्मणा राक्षसानां निवासार्थं यथा इन्द्रस्य अमरावती। तत्र त्वं बस भद्रं ते लङ्कायां न अत्र संशयः। हेमप्राकारपरिकाः
यन्त्रशस्त्रसमावृता रमणीया पुरी सा हि रुक्मय वैडूर्यतोरणा राक्षसैः सा परित्यक्ता पुरा विष्णुभय अर्दितैः शून्या रक्षोगणैः सर्वे रसातल तलं गतैः शून्या सम्प्रति लङ्का सा प्रभुः तस्या न विद्यते सत्वं तत्र निवासाय गच्छ पुत्र यथा सुखं निर्दोषः तत्र ते वासः न बाधः तत्र कस्यचित् एतत् श्रुत्वा स धर्मात्मा धर्मिष्ठं वचनं पितुः निवासयामास तदा लङ्कां पर्वतमूर्धनि नैऋतानां सहस्रैः तु हृष्टैः प्रमुदितैः सदा अचिरेण एव कालेन सम्पूर्णा तस्य शासना स तु तत्र अवसत् प्रीतः धर्मात्मा नैऋतऋषभः समुद्रपरिकायां स लङ्कायां विश्रव आत्मजः काले काले तु धर्मात्मा पुष्पकेन धनेश्वरः अभ्यागच्छद् विनीतात्मा पितरं मातरं च हि स देवगन्धर्वगणैः अभिष्टुतः तथा अप्सरो नृत्यविभूषित आलयः गभस्तिभिः सूर्यम् इव अववासयन् पितुः समीपं प्रययौ स वित्तपः इतः श्रीमद्रामायणे वाल्मीकि आदिकाव्ये उत्तरकाण्डे तृतीय सर्गः सीतारामाभ्यां नमः। चतुर्थः सर्गः श्रुत्वा अगस्त्य ईदितं वाक्यं रामः विस्मयमागतः कथम् आसीत् लङ्कायां सम्भवः रक्षसां पुरा ततः शिरः कम्पयित्वा त्रेताग्निसमविग्रहं तम् अगस्त्यं मुहुः दृष्ट्वा स्मयमानः अभ्यभाषत भगवन् पूर्वमपि एषा लङ्का आसीत् पिशिताशिनां श्रुत्वा इदं भगवद्वाक्यं जातः मे विस्मयः परः पुलस्त्य वंशात् उद्भूताः राक्षसा इति न श्रुतम् इदानीम् अन्यतः चापि सम्भवः कीर्तितः त्वया रावणात् कुम्भकर्णाश्च प्रहस्ताद् विकटात् अपि रावणस्य च पुत्रेभ्यः किं नु ते बलवत्तराः क येषां पूर्वकः ब्रह्मन् किन्नामा च बलोत्कटः अपराधं च कं प्राप्य विष्णुना द्राविता कथम् एतद्विस्तरतः सर्वं कथयस्व मम अनघ कुतूहलम् इदं मुख्यं नुद भानुः यथा तमः राघवस्य वच श्रुत्वा संस्कार अलङ्कृतं शुभम् अत विस्मयमानः तम् अगस्त्यः प्राह राघवं प्रजापतिः पुरा सृष्ट्वा अपः सलिलसम्भवः तासां गोपायने सत्त्वान् असृजत् पद्मसम्भवः ते सत्त्वाः सत्त्वकर्तारं विनीतवत् उपस्थिताः किं कुर्म इति भाषन्तः क्षुत् पिपासा भय अर्दिताः प्रजापतिस्तु तान् सर्वान् प्रत्याह प्रहसन्निव आभाष्य वाचा यत्नेन रक्षध्वम् इति मानद रक्षामिति तत्र अन्यैः यक्षामिति च अपरैः अभुक्षितैः उक्तः ततः तानाः भूतकृत् रक्षाम इति यैः उक्तं राक्षसाः ते भवन्तु वः यक्षाम इति यैः उक्तं यक्षा ये भवन्तु वः तत्र हेतिः प्रहेतिश्च भ्रातरौ राक्षस अधिपौ मधुकैडभसङ्काशौ बभूवुः अरिन्दमौ प्रहेति धार्मिकः तत्र तपो वनगतः तथा हेतिः दारक्रियार्थं तु परं यत्नम् अथ अकरोत् सा काल भगिनीं कन्यां भयां नाम महाभयाम् उदावहत् अमेयात्मा स्वयमेव महामतिः स तस्यां जनयामास हेति राक्षसपुङ्गवः पुत्रं पुत्रवतां श्रेष्ठः विद्युत्केशम् इति श्रुतम् विद्युत्केशः हेतिपुत्रः स दीप्त अर्कसमप्रभः व्यवर्धत महातेजाः तोयमद्य इव अम्बुजम् स यदा यौवनं भद्रम् अनुप्राप्तः निशाचरः ततो धारक्रियां यस्य कर्तुं व्यवसितः पिता सन्ध्यादुहितरं सो अथ सन्ध्यातुल्यां प्रभावतः वरयामास पुत्रार्थं हेति राक्षसपुङ्गवः अवश्यमेव दातव्या परस्मै सा इति सन्ध्यया चिन्तयित्वा सुता दत्ता विद्युत्केशाय राघव सन्ध्यायाः तनयां लब्ध्वा विद्युत्केशः निशाचरः रमते स तया सार्धं पौलोम्या मघवानिव केनचित्तु अथ कालेन रामसालकटङ्कडा विद्युत्केशात् गर्भमाप गणराजिः इव अर्णवात् ततः सा राक्षसी गर्भसमप्रभं प्रसूता मन्दरं गत्वा गङ्गागर्भमिव अग्निजं समुत्सृज्य तु सा गर्भं विद्युत्केशरथ अर्थिनी
रेमे तु सार्धं पतिना विस्मृत्य सुतम् आत्मजम् उत्सृष्टः तु तदा गर्भः घनशब्दसमस्वनः तया उत्सृष्टः स तु शिशुः शरद् अर्कसमुद्युतिः निधाय आस्ये स्वयं मुष्टिं रुरोध शनकैः तदा ततो वृषभमास्ताय पार्वत्या सहितः शिवः वायुमार्गेण गच्छन् वै शुश्राव रुदितस्वनम् अपश्यद् उमया सार्धं रुदन्तं राक्षसात्मजं कारुण्यभावात् पार्वत्या भवः त्रिपुरसूदनः तं राक्षस आत्मजं चक्रे मातुः एव वयः समम् अमरं चैव तं कृत्वा महादेवः अक्षरः अव्ययः पुरम् आकाशगं प्रादात् पार्वत्याः प्रियकाम्यया उमया अपि वरो दत्तः राक्षसीनां नृपात्मज सद्य उपलब्धिः गर्भस्य प्रसूतिः सद्य एव वयप्राप्तिं मातुरेव वयस्समं ततः सुकेशः वरदानगर्वितः श्रियं प्रभोः प्राप्य हरस्य पार्श्वतः चचार सर्वत्र महान् महामतिः खगं पुरं प्राप्य पुरन्दरो यथा इत्याशे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये उत्तरकाण्डे चतुर्थः सर्गः सीतारामाभ्यां नमः। पञ्चमः सर्गः सुकेशं धार्मिकं दृष्ट्वा वरलब्धं च राक्षसं घ्रामिणीः नाम गन्धर्वः विश्वावसुः समप्रभः तस्य देववती नाम द्वितीया श्रीः इव आत्मजा त्रिषु लोकेषु विख्याता रूपयौवनशालिनी तां सुकेशाय धर्मात्मा ददौ रक्षश्रियं यथा वरदानकृत ऐश्वर्यं सा तं प्राप्य पतिं प्रियम् आसीत् देववती तुष्टा धनं प्राप्य इव निर्धनः स तया सह संयुक्तः रराज रजनीचरः अञ्जनात् अभिनिष्क्रान्तः करेणु इव महागजः ततः काले सुकेशः तु जनयामास राघव त्रीन् पुत्रान् जनयामास त्रेताग्निसमविग्रहान् माल्यवन्तं सुमालिं च मालिं च बलिनाम्बरं त्रिनेत्रसमान् पुत्रान् राक्षसान् राक्षसाधिपः त्रयः लोकाः इव अव्यग्राः स्थिताः त्रय इव अग्नयः त्रयो मन्त्रा इव अत्युग्राः त्रयः घोरा इव आमयाः त्रयः सुकेशस्य सुताः त्रेताग्निसमतेजसः विवृद्धिम् अगमन् तत्र व्याधय उपेक्षिता इव वरप्राप्तिं पितुः ते तु ज्ञात्वा ऐश्वर्यं तपोबलात् तपः तप्तुं गता मेरुं भ्रातरं कृतनिश्चयाः प्रगृह्य नियमान् घोरान् राक्षसाः नृपसत्तम विचेरुः ते तपो घोरं सर्वभूतभयावहं सत्य आर्जव शम उपेतैः तपोभिः भुवि दुर्लभैः संतापयन्तः त्रीन् लोकान् सदा स देव असुरमानुषान् ततो विभुश्चतुर्वक्त्रः विमानवरमाश्रितः सुकेशपुत्रान् आमन्त्र्य वरदः अस्मि इति अभाषत ब्रह्माणं वरदं ज्ञात्वा स इन्द्रैः देवगणैः वृतम् ऊचुः प्राञ्जलयः सर्वे वेपमाना इव द्रुमाः तपसा आराधितः देव यदि नः दिशसे वरं अजेया शत्रुहन्तारः तथैव चिरजीविनः प्रभविष्णवः भवाम इति परस्परम् अनुव्रताः एवं भविष्यत इत्युक्त्वा शुकेशतनयान् विभुः स ययो ब्रह्मलोकाय ब्रह्मा ब्राह्मणवत्सलः वरं लब्ध्वा तु ते सर्वे राम रात्रिचराः तदा सुरासुरान् प्रबादन्ते वरदान सुनिर्भयाः तैः बाध्यमानाः त्रिदशाः स ऋषिसङ्गाः स चारणाः त्रातारं न अधिगच्छन्ति निरयस्ताः यथा नराः अत ते विश्वकर्माणं शिल्पिनां वरम् अव्ययम् ऊचुः समेते सम्मृष्टाः राक्षसाः रघुसत्तम ओजस्तेजो बलवतां महताम् आत्मतेजसा गृहकर्ता भवानेव देवानां हृदय ईप्सितम् अस्माकमपि तावत् त्वं गृहं कुरु महामते हिमवन्तम् उपाश्रित्य मेरुं मन्दरमेव वा महेश्वर गृहप्रख्यं गृहं नः क्रियतां महत् विश्वकर्मा ततस्तेषां राक्षसानां महाभुजः निवासं कथयामास शक्रस्य इव अमरावतीम् दक्षिणस्य उददेहे तीरे त्रिकूटो नाम पर्वतः सुबेल इति च अपि अन्यः द्वितीयः राक्षसेश्वरः शिखरे तस्य शैलस्य मध्यमे अम्बुदसन्निभे शकुनैः अपि दुष्प्रापे टङ्कच्छिन्न चतुर्दिशि
त्रिंशत् योजनविस्तीर्णा शतयोजनम् आयता स्वर्णप्राकारसंविता हेमतोरणसंवृता मया लङ्का इति नगरी शक्र आज्ञप्तेन निर्मिता तस्यां वसत दुर्दर्शाः यूयं राक्षसपुङ्गवाः अमरावतीं सम् आसाद्य स इन्द्र इव दिवौकसवः लङ्कादुर्गं समासाद्य राक्षसैः बहुभिः वृताः भविष्यत दुरादर्शाः शत्रूणां शत्रुसूदनाः विश्वकर्मवचः श्रुत्वा ततस्ते राक्षसोत्तमाः सहस्र अनुचराः भूत्वा गत्वा ताम् अवसन्पुरीं दृढप्राकारपरिकां हेमैः गृहशतैः वृतां लङ्काम् अवाप्य ते हृष्टाः न्यवसन् रजनीचराः तस्मिन्नेव काले तु यथा कामं च राघव नर्मदा नाम गन्धर्वी बभूव रघुनन्दन तस्याः कन्यात्रयं हि आसीत् श्री कीर्ति समुद्यतिः ज्येष्ठक्रमेण सा तेषां राक्षसानाम् अराक्षसीः कन्याः ताः प्रददौ हृष्टाः पूर्णचन्द्रनिबाणनाः त्रयाणां राक्षसेन्द्राणां तिस्रः गन्धर्वकन्यकाः दत्ता मात्रा महाभागाः नक्षत्रे भगदैवते कृतदारास्तु ते राम सुकेश तनयाः तदा चिक्रीडुः सह भार्याभिः अप्सरोभिः इव अमराः ततो माल्यवतः भार्या सुन्दरी नाम सुन्दरी तस्यां जनयामास यद् अपत्यं निबोध तत् वज्रमुष्टिः विरूपाचः दुर्मुखश्चैव राक्षसः सुप्रज्ञः यज्ञकोपश्च मत्तोन्मत्तौ तथैव च अनला च अभवत्कन्या सुन्दर्यां राम सुन्दरी सुमालिन्या अपि भार्या आसीत् पूर्णचन्द्रनिबाणना नाम्ना केतुमती राम प्राणेभ्यो अपि गरीयसी सुमाली जनयामास यदपत्यं निशाचरः केतुमत्या महाराज तन्निबोध अनुपूर्वशः प्रहस्तः अकम्पनश्चैव विकटः कालिकामुखः धूम्राक्षश्चैव दण्डश्च सुपार्श्वश्च महाबलः संह्रादिः प्रगसश्चैव भासकर्णश्च राक्षसः राकापुष्पोत्कटा चैव कैकसी च शुचिस्मिताः कुम्भीनसी च इत्येते सुमालेहे प्रसवाः स्मृताः मालेहे तु वसुधा नाम गन्धर्वी रूपशालिनी भार्या आसीत् पद्मपत्राक्षी सुअक्षी यच्छीवरोपमा सुमालेहे अनुजः तस्यां जनयामास यत् प्रभो अपत्यं कथ्यमानं तु मया त्वं शृणु राघव अनिलश्चैव हरः सम्पातिरेव च एते विभीषण अमात्या मालेयाः ते निशाचराः ततस्तु ते राक्षसपुङ्गवाः त्रयः निशाचरैः पुत्रशतैश्च संवृताः सुरान् सह इन्द्रान् ऋषिनागयक्षान् बबाधिरेतान् बहुवीर्यदर्पिताः जगद्भ्रमन्तः निलवद्दुरासदाः रणेषु मृत्युप्रतिमान तेजसः वरप्रदानात् अपि गर्विताः भृशं क्रतुक्रियाणां क्रतुक्रियाणां प्रशमं कराः सदा इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये उत्तरकाण्डे पञ्चमसर्गः सीतारामाभ्यां नमः। षष्ठः तैः वद्यमाना देवाश्च ऋषयश्च तपोधनाः अभयार्ताः शरणं जग्मुः देवदेवं महेश्वरं जगत्सृष्टि अन्तकर्तारम् अजम् अव्यक्तरूपिणम् आधारं सर्वलोकानाम् आराध्यं परमं गुरुं ते समेत्य तु कामारिं त्रिपुरारिं त्रिलोचनम् ऊचुः प्राञ्जलयः देवाः भय गद्गदभाषिणः सुकेशपुत्रैः भगवन् पितामहवरः उद्धतैः प्रजा अध्यक्ष प्रजाः सर्वाः बाध्यन्ते रिपुबाधनैः शरण्यानि अशरण्यानि हि आश्रमाणि कृतानि नः स्वर्गात् च देवान् प्रच्छाव्य स्वर्गे क्रीडन्ति देववत् अहं विष्णुः अहं रुद्रः ब्रह्मा अहं देवराटहम् अहं यमश्च वरुणश्च इन्द्रो अहं रविः अपि अहम् इति माली सुमाली च माल्यवांश्चैव राक्षसाः बाधन्ते समर उद्दर्शाः ये च तेषां पुरस्सराः तन्नः देव भयार्थानाम् अभयं दातुमर्हसि आशिवं बभुः आस्ताय जहि वै देवकण्टकान्
इत्युक्तः तु सुरैः सर्वैः कपर्दी नीललोहितः सुकेशं प्रति स अपेक्षः प्राह देवगणान् प्रभुः अहं तान् न हनिष्यामि मम अवध्याहि ते असुराः किं तु मन्त्रं प्रदास्यामि यो वै तान् निहनिष्यति एतम् एव सम् उद्योगं पुरस्कृत्य महर्षयः गच्छध्वं शरणं विष्णुं हनिष्यति स तान् प्रभुः ततस्तु जयशब्देन प्रतिनन्द्य महेश्वरं विष्णोः समीप आजग्मुः निशाचरभयार्दिताः शङ्खचक्रधरं देवं प्रणम्य बहुमान्य च ऊचुः सम्भ्रान्तवत् वाक्यं सुकेशतनयान् प्रति सुकेशतनयैः देव त्रिभिः त्रेताग्निसन्निभैः आक्रम्य वरदानेन स्थानानि अपहृतानि नः लङ्का नाम पुरी दुर्गा त्रिकूटशिखरे स्थिता तत्र स्थिताः प्रबादन्ते सर्वान् नः क्षणादाचराः स त्वम् अस्मद् हितार्थाय जहीतान् मधुसूदन शरणं त्वां वयं प्राप्ताः गतिः भव सुरेश्वर चक्रकृत्थ आस्य कमलात् निवेदय यमाय वै भयेषु अभयदः अस्माकं न अन्यो अस्ति भवता विना राक्षसान् समरे हृष्टान् सानुबन्धान् मद उद्हतान् नुध त्वं नः भयं देव निहारमिव भास्करः राक्षसान् समरे हृष्टान् सानुबन्धान् मद उद्हतान् नुद त्वं नः भयं देव निहारमिव भास्करः इत्येवं देवतैः उक्तः देवदेवः जनार्दनः अभयं भयदः हरीणां दत्त्वा देवान् उवाचः सुकेशं राक्षसं जाने ईशानवरदर्पितं तांश्च अस्य तनयान् जाने येषां ज्येष्ठः स माल्यवान् तानहं सम अतिक्रान्तमर्यादान् राक्षस अधमान् निगनिष्यामि संक्रुद्धः सुरा भवत विज्वराः इत्युक्ताः ते सुराः सर्वे विष्णुना प्रभविष्णुना यथा आवासं ययुः हृष्टाः प्रशंसन्तः जनार्दनं विबुधानां समुद्योगं माल्यवांस्तु निशाचरः श्रुत्वा तौ भ्रातरौ वीरौ इदं वचनमब्रवीत् अमरा ऋषयश्चैव सङ्गम्य किल शङ्करम् अस्मद्वधं परीप्सन्त इदं वचनम् अब्रुवन् शुकेशतनयाः देव वरदानबलोद्धताः बाधन्ते अस्मान् समुद्धृताः घोररूपाः पदे पदे राक्षसैः अभिभूताः स्मः न शक्ताः स्म प्रजापते स्वेषु सद्मसु संस्थानं भयात् तेषां दुरात्मनां तद् अस्माकं हितार्थाय जहीतांश्च त्रिलोचन राक्षसान् कुङ्कृतेन एव दः प्रदहताम्बर इत्येवं त्रिदशैः उक्तः निशम्य अन्धकसूदनः शिरः करं च दुन्वान इदं वचनमब्रवीत् अवध्या मम ते देवाः सुकेशतनयारणे मन्त्रं तु वः प्रदास्यामि यः तान् वै निगनिष्यति य असौ चक्रगदापाणिः पीतवासा जनार्दनः हरिः नारायणः श्रीमान् शरणं तं प्रपद्यत हरात् अवाप्य ते मन्त्रं काम हरिम् अभिवाद्य च नारायण आलयं प्राप्य तस्मै सर्वं निवेदयन् ततो नारायण उक्ताः देवाः इन्द्रपुरोगमाः सुर हरीन् तान् हनिष्यामि सुरा भवत निर्भयाः देवानां भयभीतानां हरिणा राक्षस ऋषभौ प्रतिज्ञातः वदो अस्माकं चिन्त्यतां यदि क्षमं हिरण्यकशिपोः मृत्युः अन्येषां च सुरद्विषां नमुचिकीकालनेमिश्च संह्रादः वीरसत्तमः राधेयः बहुमायी च लोकपालः अथ धार्मिकः यमलार्जुनौ च हार्दिक्यः शुम्भश्चैव निशुम्भकः असुरा दानवाश्चैव सत्त्ववन्तः महाबलाः सर्वे समरम् आसाद्य न श्रूयन्ते अपराजिताः सर्वैः क्रतुशतैः इष्टं सर्वे मायाविदस्तथा सर्वे सर्वास्त्रकुशलाः सर्वे शत्रुभयङ्कराः नारायणेन निहताः शतशः अथ सहस्रशः एतत् ज्ञात्वा तु सर्वेषां क्षमं कर्तुम् इह अर्हत दुःखं नारायणं जेतुं यः नः हन्तुमिच्छ इह इच्छति ततः सुमाली माली च श्रुत्वा माल्यवतो वचः ऊजतुः भ्रातरं ज्येष्ठम् अश्विनौ इव वासवं सुअधीतं दत्तम् इष्टं च ऐश्वर्यं परिपालितम् आयुः निरामयं प्राप्तं सुधर्मः स्थापितः पथि देवसागरम् अक्षोभ्यं शस्त्रैः सम् अवगाह्य च जिताः द्विषः हि
अप्रतिमाः तन्नः मृत्युकृतं वयं नारायणश्च रुद्रश्च शक्रश्चापि यमः तथा अस्माकं प्रमुखे स्थातुं सर्वे बिभ्यति सर्वदा विष्णोः द्वेषस्य नास्ति एव कारणं राक्षसेश्वर देवानामेव दोषेण विष्णोः प्रचलितं मनः तस्मात् अद्य एव सहिताः सर्वे अन्योन्यसमावृताः देवानेव जिगांसामः येभ्यः दोषः समुत्थितः एवं सम्मन्त्रय बलिनः सर्वसैन्यसमावृताः उद्योगं घोषयित्वा तु सर्वे नैऋतपुङ्गवाः युद्धाय निर्ययुः क्रुद्धाः जम्बवृत्रादयः यथा इति ते राम सम्मन्त्र्य सर्व उद्योगेन राक्षसाः युद्धाय निर्ययुः सर्वे महाकाया महाबलाः स्यन्दनैः वारणैश्चैव हयैश्च करिसन्निभैः करैः गोभिः अथ उष्ट्रैश्च शिशुमारैः भुजङ्गमैः मकरैः कच्छपैः मीनैः विहङ्गैः गरुडोपमैः सिंहैः व्याघ्रैः वराहैश्च सृमरैः चमरैरपि त्यक्त्वा लङ्कां गताः सर्वे राक्षसा बलगर्विताः प्रयाता देवलोकाय योद्धुं दैवतशत्रवः लङ्काविपर्ययं दृष्ट्वा यानि लङ्का आलयानि अथ भूतानि भयदर्शानि विमनस्कानि सर्वशः रथोत्तमैः उह्यमानाः शतशः अथ सहस्रशः प्रयाता राक्षसाः तूर्णं देवलोकं प्रयत्नतः रक्षसामेव मार्गेण दैवतानि अपचक्रमुः भौमाश्चैव अन्तरिक्षाश्च काल आज्ञप्ताः भयावहाः उत्पाता राक्षसेन्द्राणाम् अभावाय समुत्थिताः अस्तीनि मेघाः ववृषुः उष्णं शोणितमेव च वेलां समुद्रश्च आक्रान्ताः चेलुः चापि अथ भूधराः अट्टहासान् विमुञ्चन्तः गणनादसमस्वनाः वाष्यन्त्यश्च शिवाः तत्र दारुणं घोरदर्शनाः सम्पतन्ति अथ भूतानि दृश्यन्ते च यथाक्रमं गृध्रचक्रं महच्च अत्र प्रज्वाल उद्गारिभिः मुखैः रक्षोगणस्य उपरिष्टात् परिभ्रमति कालवत् कपोता रक्तपादाश्च सारिका विद्रुतायैः काका वाष्यन्ति तत्रैव बिडालाभै द्विपादयः उत्पातान् तान् अनादृत्य राक्षसा बलदर्पिताः यान्ति एव न निवर्तन्ते मृत्युपाश अवपाशिताः माल्यवांश सुमाली च माली च सुमहाबलः पुरस्सराः राक्षसानां ज्वलिता इव पावकाः माल्यवन्तं तु ते सर्वे माल्यवन्तमिव अचलं निशाचराः आश्रयन्ति दातारमिव देवताः तद्बलं राक्षसेन्द्राणां महा अभ्रगणनादितं जय ईप्स्यया देवलोकं ययौ माल्यवशे स्थितं राक्षसानां समुद्योगं तं तु नारायणप्रभुः देवदूतात् उपश्रुत्य चक्रे युद्धे तदा मनः स सज्ज आयुधतूणीरः वैनतेय उपरि स्थितः आसाद्य कवचं दिव्यं सहस्र अर्कसमद्युति आबध्य शरसम्पूर्णे इषुधि विमले तदा श्रोणिसूत्रं च खड्गं च विमलं कमलक्षणः शङ्खचक्र गदाशार्ग खड्गांश्चैव वरायुधान् सुपर्णं गिरिसङ्काशं वैनतेयम् अथ आस्थितः राक्षसानाम् अभावाय ययौ तूर्णतरं प्रभुः सुपर्णपृष्ठे च स बभौ श्यामः पीताम्बरो हरिः काञ्चनस्य गिरेः शृङ्गे स तडित्थोयदः यथा स सिद्धदेवर्षिमहाउरगैश्च गन्धर्वयच्चैः उपगीयमानः सम् आससाद असुरसैन्यशत्रुः चक्र असीशार्ङ्ग आयुधशङ्खपाणिः सुपर्णपक्ष अनिल नुन्नपक्षं भ्रमत्पताकं प्रविकीर्णशस्त्रं चचाल तद्राक्षसराजसैन्यं चलोपलं नीलमिव अचल अग्रं ततश्रितैः शोणितमांसरूषितैः युगान्तवैश्वानरतुल्यविग्रहैः निशाचराः सम्परिवार्य माधवं वरायुधैः निर्बिबुधुः सहस्रशः इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये उत्तरकाण्डे षष्ठः सर्गः सीतारामाभ्यां नमः। सप्तमः सर्गः नारायणगिरिं ते तु गर्जन्तः राक्षस अम्बुदाः अर्दयन्तः अस्त्रवर्षेण वर्षेण इव अद्रिम् अम्बुदाः श्यामावदातः
तैः विष्णुः नीलैः नक्तं चरोत्तमैः वृतः गिरीव अयं वर्षमाणैः पयोदरैः शलभाः इव केदारं मशका इव पावकं यथा अमृतघटं दंशाः मकराः इव च अर्णवं तथा रक्षोधनुर्मुक्ताः वज्र अनिलमनोजवाः हरिं विशन्ति स्म शराः लोकाः इव विपर्यये स्यन्दनैः स्यन्दनगताः गजैश्च मूर्धगाः अश्व आरोहाः तथा अश्वैश्च पादाताश्च अम्बरे स्थिताः राक्षसेन्द्राः गिरिनिभाः शरैः शक्तिरुष्टितोमरैः निरुश्वासं हरिं चक्रुः प्राणायामा इव द्विजं निशाचरैः ताड्यमानः मीनैरिव महा उदधिः शार्ङ्गमायम्य दुर्दर्शः राक्षसेभ्यः असृजत्शरान् शरैः पूर्ण आयत उत्सृष्टैः वज्रकल्पैः मनोजवैः चिच्छेद विष्णुः निशितैः शतशः अथ सहस्रशः विद्राव्य शर्वर्षेण वर्षं वायुरिव उत्थितं पाञ्चजन्यं महाशङ्कं प्रदद्मौ पुरुषोत्तमः सः अम्बुजः हरिणां मातः सर्वप्राणेन शङ्कराट् ररास भीमनिर्ह्लादः त्रैलोक्यं व्यथयन्निव शङ्कराजरवः सो अथ त्रासयामास राक्षसान् मृगराज इव अरण्ये स मधानिव कुञ्जरान् न शेकुः अश्वाः संस्थातुं विमदाः कुञ्जरा अभवन् स्यन्दनेभ्यः च्युता वीराः शङ्करावित दुर्बलाः शार्ङ्गचापविनिर्मुक्ताः वज्रतुल्य आननाः शराः विदार्यतानि रक्षांसि सुपुङ्का विविशुः क्षितिं विद्यमानाः शरैः सङ्ख्ये नारायणकरच्युतैः निपेतु राक्षसा भूमौ शैला वज्रहता इव व्रणानि परगात्रेभ्यः विष्णुचक्रकृतानि असृक्षणन्ति दाराभिः स्वर्णदारा इव अचलाः शङ्कराजरवश्चापि शार्ङ्गचापरवस्तथा राक्षसानां रवांशापि ग्रसते वैष्णवः रवः तेषां शिरोधरान् दूतान् शरध्वजधनुंषि च रथान् पातकाः तूणीरांश्चिच्छेद स हरिः शरैः सूर्यादिव कराघोराः वारि ओगा इव सागरात् पर्वतात् इव नागेन्द्राः धार ओघा इव च अम्बुदात् तथा शार्ङ्गविनिर्मुक्ताः शरा नारायण ईरिताः निर्धावन्ति ईशवः तोर्णं शतशः अथ सहस्रशः शरभेण यथा सिंहाः सिंहेन दुरदेन यथा व्याघ्राः व्याघ्रेण द्वीपिनः यथा द्वीपिनः इव यथा श्वानः शुना मार्जारकः यथा मार्जारेण यथा सर्पाः सर्पेण च यथा आकवः तथा ते राक्षसाः सर्वे विष्णुना प्रभविष्णुना द्रवन्ति द्राविताश्च अन्ये शायिताश्च महीतले राक्षसानां सहस्राणि निगत्य मधुसूदनः वारिजं पूरयामास तोयं सुरराटिव नारायण शरत्रस्तं शङ्खनाद सुविह्वलं ययौ लङ्काम् अभिमुखं प्रभग्नं राक्षसं बलं प्रभग्रे राक्षसबले नारायण शर आहते सुमालीशरवर्षेण निववाररणे हरिं स तु तं चादयामास नीहार इव भास्करं राक्षसाः सत्त्वसम्पन्नाः पुनः धैर्यं समाददुः अथ सो अभ्यपतत् रोषात् राक्षसः बलदर्पितः महानादं प्रकुर्वाणः राक्षसान् जीवयन्निव उत्क्षिप्य लम्ब आभरणं दुन्वन् करमिव द्विपः ररस राक्षसः हर्षास तडितोयदः यथा सुमालेः नर्दतः तस्य शिरः ज्वलितकुण्डलं चिच्छेदयन्तुः अश्वाश्च भ्रान्ताः तस्य तु रक्षसः तैः अश्वैः भ्राम्यते भ्रान्तैः सुमाली राक्षसेश्वरः इन्द्रिय अश्वैः परिभ्रान्तैः धृतिहीनः यथा नरः ततो विष्णुं महाबाहुं प्रपतन्तं रणाजिरे कृते सुमालेः अश्वैश्च रथे विष्णुरथं प्रति माली च अभ्यद्रवत् युक्तः प्रगृह्य स शरं धनुः मालेः धनुःच्युता बाणाः कार्तस्वरविभूषिताः विविशुः हरिम् आसाद्य क्रौञ्चं पत्ररता इव अर्ध्यमानः शरैः सोऽत मालिमुक्तैः सहस्रशः चुक्षुभेन रणे विष्णुः जितेन्द्रियः इव आदिभिः अथ मौर्वीस्वनं कृत्वा भगवान् भूतभावनः मालिनं प्रति बाणवोगान् ससर्ज असि गदाधरः ते मालिदेहम् आसाद्य वज्रविद्युत्प्रभा शराः पिबन्ति रुतिरं तस्य नागा इव सुदारसं मालिनं विमुखं कृत्वा शङ्खचक्रगदाधरः मालिमौलिं ध्वजं चापं वाजिनश्चापि अपातयत् वीरतस्तु गदां गृह्य माली नक्तञ्चरोत्तमः आपुप्लुवे गदापाणिः गिरि
अग्रादिव केसरी गदया गरुड ईशानम् इव च अन्तकः ललाटदेशे अभ्यघनत् वज्रेण इन्द्रः यथा अचलं गदया अभिगतः तेन मालिना गरुडः वृषं रणात् पराङ्मुखं देवं कृतवान् वेदनातुरः प्राङ्मुखः कृते देवे मालिना गरुडेन वै उदतिष्ठत् महान् शब्दः रक्षसाम् अभिनर्दतां रक्षसां रुवतां रावं श्रुत्वा हरिहय अनुजः तिर्यगास्ताय संक्रुद्धः पक्षीशः भगवान् हरिः पराङ्मुखः अपि उत्ससर्ज मालेः चक्रं जिगांसया तत्सूर्यमण्डल आभासं स्वभासा भासयन्नभः कालचक्रनिभं चक्रं मालेः शीशम् अपातयत् तच्छिरः राक्षसेन्द्रस्य चक्र उत्कृतं विभीषणं पपात रुधिर उद्गारि पुरा राहुर्शिरः यथा ततः सुरैः सम्प्रहृष्टैः सर्वप्राणसमीरितः सिंहनादरवः मुक्तः साधुदेव इति अबादिभिः मालिनं निहतं दृष्ट्वा सुमाली माल्यवानपि स बलौ शोकसन्तप्तौ लङ्कामेव प्रधावितौ गरुडस्थौ सम् आश्वस्तः सन्निवृत्य यदा पुरा राक्षसान्ध्रावयामास पक्षवातेन कोपितः चक्रकृत्त आस्य कमला गदा सञ्चूर्णित उरसः लाङ्गल ग्लपितग्रीवाः मुसलैः भिन्नमस्तकाः केचिच्चैव असिना चिन्नाः तथा अन्ये शरताडिताः निपेतुः अम्बरातूर्णं राक्षसाः सागर अम्बसि नारायणोऽपि ईश्वर अशनीभिः विदारयामास धनुः विमुक्तैः नक्तं चरान्दूतविमुक्तकेशान् यथा अशनीभिः स तडित् महाभ्रः भिन्न आतपत्रं पतमानशस्त्रं शरैः अपध्वस्त विनीतवेषं विनिसृत आन्त्रं भयलोलनेत्रं बलं तद् उन्मत्ततरं बभूव सिंहार्दितानामिव कुञ्जराणां निशाचराणां सककुञ्जराणां रवाश्च वेगाश्च समं बभूवुः पुराणसिंहेन विमर्दितानां ते वार्यमाना हरिबाणजालैः स्वबाणजालानि समुत्सृजन्तः धावन्ति नक्तं जरकालमेघाः वायुप्रणुन्ना इव कालमेघाः चक्रप्रकारैः विनिकृतशीर्षाः सञ्चूर्णित अङ्गाश्च गदाप्रहारैः असिप्रहारैः द्विविधा विभिन्नाः पतन्ति शैलाः इव राक्षसेन्द्राः विलम्बमानैः मणिहारकुण्डलैः निशाचरैः नीलबलाकौपमैः निपात्यमानैः ददृशे निरन्तरं निपात्यमानैः इव नीलपर्वतैः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये उत्तरकाण्डे सप्तमः सर्गः। सीतारामाभ्यां नमः। अष्टमः सर्गः। हन्यमाने बले तस्मिन् पद्मनाभेन पृष्ठतः माल्यवान् सन्निवृत्तो अथ वेळामेत्य इव अर्णवः संरक्तनयनः क्रोधात् चलन् मौलिः निशाचरः पद्मनाभम् इदं प्राह वचनं पुरुषोत्तमं नारायण न जानीषे शास्त्रधर्मं पुरातनम् आयुद्धमनसः भीतान् अस्मान् हंसि यथा इतरः पराङ्मुखपदं पापं यः करोति सुरेश्वर स हन्ता न गतः स्वर्गं लभते पुण्यकर्मणां युद्धश्रद्धा अथवा ते अस्ति शङ्खचक्रगदाधर अहं स्थितो अस्मि पश्यामि बलं दर्शय यत्तव माल्यवन्तं स्थितं दृष्ट्वा माल्यवन्तमिव अचलम् उवाच राक्षसेन्द्रं तं देवराज अनुजः बली युष्मत्तः वै भीतानां देवानां वै मया अभयं राक्षस उत्सादनं दत्तं तद् एतत् अनुपाल्यते प्राणैः अपि प्रियं कार्यं देवानां हि सदा मया सो अहं वः निगनिष्यामि रसातलगतानपि देवदेवं ब्रुवाणं तं रक्त अम्बुरुह लोचनं शक्त्या बिभेद संक्रुद्धः राक्षसेन्द्रः भुजान्तरे माल्यवत् भुज निर्मुक्ताः शक्तिघण्टाकृतस्वना हरेः उषसि बभ्राज मेघस्थ इव शतह्रदा ततस्तामेव च उत्कृत्य शक्तिधरप्रियः माल्यवन्तं समुद्दिश्य चिक्षेप अम्बुर्हेक्षणः स्कन्द उत्सृष्टेव सा शक्तिः गोविन्दकरनिसृता काङ्क्षन्ति राक्षसम्प्रायात् महा उल्का इव अञ्जनाचलं सा तस्य उरसि विस्तीर्णे हारभार अवभासिते आपतराक्षसेन्द्रस्य गिरिकूट इव अशनिः तया भिन्न तनुत्राणः प्राविशद् विपुलं तमः माल्यवान् पुनः आश्वस्तः तस्थौ गिरिः इव अचलः
ततः कालायसं शूलं कण्टकैः बहुभिः चितं प्रगृह्य अभ्यहनत् देवं स्तनयोः अन्तरे दृढं तथैव रणरक्तस्तु मुष्टिना वासव अनुजं ताडयित्वा धनुर्मात्रम् अपक्रान्तः निशाचरः ततो अम्बरे महान् शब्दः साधु साधु इति च उत्थितः आहूय राक्षसः विष्णुं गरुडं चापि अताडयत् वैनतेयः ततः क्रुद्धः पक्षवातेन राक्षसं व्यपोहत् बलवान् वायुः शुष्कपर्णचयं यथा द्विजेन्द्रपक्षवातेन द्रावितं दृश्य पूर्वजं सुमाली स्वबलैः सार्धं लङ्काम् अभिमुखः ययौ पक्षवात् बल उद्धूतः माल्यवानपि राक्षसः स्वबलेन समागम्य ययौ लङ्कां क्रियावृतः एवं ते राक्षसा राम हरिणा कमलेक्षण बहुशः संयुगे भग्नाः हतप्रवरनायकाः अशुक्नवन्तः ते विष्णुं प्रतियोद्धुं बल अर्दिताः त्यक्त्वा लङ्कां गता वस्तुं पातालं सखपत्न्यः सुमालिनं समासाद्य राक्षसं रघुसत्तमः स्थिताः प्रख्यातवीर्याः ते वंशे सालकटङ्कणे ये त्वया निगताः ते तु पौलस्त्याः नाम राक्षसाः सुमाली माल्यवान् माली ये च तेषां पुरस्सराः सर्वे एते महाभागाः रावणात् बलवत्तराः न च अन्यः राक्षसान् हन्ता सुरारीन् देवकण्टकान् ऋते नारायणं देवं शङ्खचक्रगदाधरं भवान् नारायणः देवः चतुर्बाहुः सनातनः राक्षसान् हन्तुमुत्पन्नः हि अजय्यः प्रभुः अव्ययः नष्टधर्मव्यवस्थानां काले काले प्रजागरः उत्पद्यते दस्युवदे शरणागतवत्सलः एषा मया तव नराधिपराक्षसानामुत्पत्तिः अद्य कथिता सकला यथावत् भूयः निबोधरघुसत्तमरावणस्य जन्मप्रभावमतुलं सुतस्य सर्वं चिरात् सुमाली व्यचरद्रसातलं स राक्षसः विष्णुभय अर्दितः तदा पुत्रैश्च पौत्रैश्च समन्वितः बली ततस्तु लङ्कामवसत् धनेश्वरः इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये उत्तरकाण्डे अष्टमः सर्गः सीतारामाभ्यां नमः। नवमः सर्गः कस्यचित्तु अथ कालस्य सुमाली नाम राक्षसः रसातलात् मर्त्यलोकं सर्वं वै विचचारः नीलजीमूतसङ्काशः तप्तकाञ्चनकुण्डलः कन्यां दुहितरं गृह्य विना पद्मम् इव श्रियं राक्षसेन्द्रः स तु तदा विचरन् वै महीतले तदा अपश्यत् स गच्छन्तं पुष्पकेण धनेश्वरं गच्छन्तं पितरं द्रष्टुं पुलस्त्य तनयं विभुं तं दृष्ट्वा अमरसङ्काशं गच्छन्तं पावकोपमं रसातलं प्रविष्टः सन् मर्त्यलोकात् स विस्मयः इत्येवं चिन्तयामास राक्षसानां महामतिः किं कृत्वा श्रेय इत्येवं वर्धेमहि कथं वयम् अथ अब्रवीत् सुतां रक्षः कैकेयीं नामतः पुत्री प्रधानकालो अयं यौवनं व्यतिवर्तते प्रत्याख्यानाच्च भीतैः त्वं न वरैः प्रतिगृह्यसे त्वत्कृते च वयं सर्वे यन्त्रिताः धर्मबुद्धयः त्वं हि सर्वगुणोपेता श्रीः साक्षादिव पुत्रिके कन्या पितृत्वं दुःखं हि सर्वेषां मानकाङ्क्षिणां न ज्ञायते च कः कन्यां वरयेत् इति कन्यके मातुः कुलं पितृकुलं यत्र चैव च दीयते कुलत्रयं सदा कन्या संशये स्थाप्य तिष्ठति सा त्वं मुनिवरं श्रेष्ठं प्रजापतिकुल उद्भवं भज विश्रवसम्पत्पुत्री पौलस्त्यं वरय स्वयं ईदृशाः ते भविष्यन्ति पुत्राः पुत्री न संशयः तेजसा भास्करसमः तादृशो अयं धनेश्वरः सा तु तद्वचनं श्रुत्वा कन्यका पितृगौरवात् तत्र गत्वा च सातस्थौ विश्रवा यत्र तप्यते एतस्मिन्नन्तरे राम पुलस्त्य तनयः द्विजः अग्निहोत्रम् उपातिष्ठत् चतुर्थ इव पावकः अविचिन्त्य तु तां वेलां दारुणां पितृगौरवात् उपसृत्य अग्रतः तस्य चरण अधोमुखी स्थिता विलिखन्ति मुहुर्भूमिम् अंगुष्ठ अग्रेण भामिनी स तु तां वीक्ष्य सुश्रोणे पूर्णचन्द्रनिभाननाम् अब्रवीत् परम उदारः दीप्यमानं स्वतेजसा भद्र कस्यासि दुहिता कुतः वा त्वमिह आगता किं कार्यं कस्य वा हेतोः तत्त्वतः ब्रूहि शोभने एवमुक्ता तु सा कन्या कृत अञ्जलिः अथ अब्रवीत् आत्मप्रभावेण मुने ज्ञातुमर्हसि मे मतं किन्तु मां विद्धि ब्रह्मर्षे शासनात् पितुः आगतां कैकेयी नाम नाम्ना अहं शेषं त्वं ज्ञातुमर्हसि कैकसी नाम नाम्ना अहं शेषं त्वं ज्ञातुमर्हसि स तु गत्वा मुनिः ध्यानं
वाक्यमेतदुवाचः विज्ञातं ते मया भद्रे कारणं यन्मनोगतं सुधा अभिलाषः मत्तः ते मत्तमातङ्गगामिनी दारुणायां तु वेलायां यस्मात् त्वं माम् उपस्थिता शृणु तस्मात् सुधान् भद्रे यादृशान् जनयिष्यसि दारुणान् दारुण आकारान् दारुण अभिजनप्रियान् प्रसविष्यसि शुश्रोणि राक्षसान् क्रूरकर्मणः सा तु तद्वचनं श्रुत्वा प्रणिपत्य अब्रवीत् वचः भगवन् ईदृशान् पुत्रान् त्वत्तः अहं ब्रह्मवादिनः न इच्छामि सुदुराचारान् प्रसादं कर्तुमर्हसि कन्यया तु एव मुक्तस्थो विश्रवा मुनिपुङ्गवः उवाच कैकसीं भूयः पूर्णेन्दुः इव रोहिणीं पश्चिमः यः तव सुतः भविष्यति शुभ आनने मम वंशानुरूपः स धर्मात्मा न संशयः एवमुक्ता तु सा कन्या रामकालेन केनचित् जनयामास बीभत्सं रक्षो रूपं सुदारुणं दशग्रीवं महादंष्ट्रं नीलाञ्जनचयोपमं ताम्रोष्टं विंशतिभुजं महाहास्यं दीप्तमूर्धजं तस्मिन् जाते ततस्तस्मिन् सज्ज्वालकवलाः शिवाः क्रव्यादाश्च अपसव्यानि मण्डलानि प्रचक्रमुः ववर्ष रुदिरं देवः मेघाश्च कर्णनिस्वनाः प्रबभो न च सूर्यः वै महा उल्काश्च अपतद्भुवि च कंपे जगति चैव बभुः वाताः सुदारुणाः अक्षोभ्यः शुभिदश्चैव समुद्रः सरितांपतिः अथ नाम अकरोत् तस्य पितामहः समः पिता दशग्रीवः प्रसूतो अयं दशग्रीवः भविष्यति तस्य तु अनन्तरं जातः कुम्भकर्णः महाबलः प्रमाणात् यस्य विपुलं प्रमाणं न इह विद्यते ततः शूर्पणखा नाम संज्ञे विकृतानना विभीषणश्च धर्मात्मा कैकेय्याः पश्चिमः सुतः कैकस्याः पश्चिमसुतः तस्मिन् जाते महासत्ये पुष्पवर्षं पपातः नभस्थाने दुन्दुभयः देवानां प्राणदंस्तदा वाक्यं चैव अन्तरिक्षे च साधु साधु इति तदा तौ तु तत्र महारण्ये ववृधाते महा ओजसौ कुम्भकर्ण दशग्रीवौ लोक उद्वेगकरौ तदा कुम्भकर्णः प्रमत्तः तु महर्षीन् धर्मवत्सलान् त्रैलोक्ये नित्य असन्तुष्टः भक्षयन् विचचारः विभीषणः तु धर्मात्मा नित्यं धर्मव्यवस्थितः स्वाध्याय नियत आहारः उवास विजितेन्द्रियः अथ वैश्रवणः देवः तत्र कालेन केनचिदागतः पितरं द्रष्टुं पुष्पकेन धनेश्वरः तं दृष्ट्वा कैकसी तत्र ज्वलन्तम् इव तेजसा आगम्य राक्षसी तत्र दशग्रीवो उवाचः पुत्र वैश्रवणं पश्य भ्रातरं तेजसावृतं भ्रातृभावे समेव चापि पश्य आत्मानं त्वम् ईदृशं दशग्रीव यत्रं कुरुष्व अमितविक्रमः तथा त्वमपि मे पुत्र भवेः वैश्रवणोपमः मातुः तद्वचनं श्रुत्वा दशग्रीवः प्रतापवान् अमर्षम् अतुलं लेभे प्रतिज्ञां च अकरोत् तदा सत्यं ते प्रतिजानामि भ्रातृतुल्यः अधिको अपि वा भविष्यामि ओजसा चैव संतापं त्यज हृद्गतम् ततः क्रोधेन तेन एव दशग्रीवः सः अनुजः चिकीर्षुः दुष्करं कर्म तपसे धृतमानसः प्राप्स्यामि तपसा कामम् इति कृत्वा अद्यवस्य च आगच्छद् आत्मसिद्ध्यर्थं गोकर्णस्य आश्रमं शुभं स राक्षसः तत्र सः अनुजः तदा तपश्चचार अतुलम् उग्रविक्रमः अतोषयच्चापि पितामहं विभुं ददौ स तुष्टश्च वरान् जयावहान् इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये उत्तरकाण्डे 9मः सर्गः सीतारामाभ्यां नमः। 10मः सर्गः अथ अब्रवीत् मुनिं रामः कथं ते भ्रातरः वने कीदृशं तु तदा ब्रह्मन् तपस्ते तेपुः महाबलाः अगस्त्यस्तु अब्रवीत् तत्र रामं सुप्रीतमानसं तान् धर्मविधीन् तत्र भ्रातरः ते समाविशन् कुम्भकर्णः ततो यतः नित्यं धर्मपथे स्थितः तथा ग्रीष्मकाले तु पञ्चाग्नीन् परितः स्थितः मेघ अम्बुसिक्तः वर्षासु वीरासनम् असेवथ नित्यं च शिशिरे काले जलमध्य प्रतिश्रयः एवं वर्षसहस्राणि 10 तस्य अपचक्रमुः
धर्मे प्रयतमानस्य सत्पथे निष्ठितस्य च विभीषणः तु धर्मात्मा नित्यं धर्मपरः शुचिः 5 वर्षसहस्राणि पादेन एकेन शिवान् समाप्ते नियमे तस्य नृतुष्टाप्सरो गणाः पपातपुष्पवर्षं च तुष्टुवुश्चापि देवताः 5 वर्षसहस्राणि सूर्यं चैव अन्ववर्तत तस्थौ च ऊर्ध्वशिरो बाहुः स्वाध्याये धृतमानसः एवं विभीषणस्यापि स्वर्गस्थितस्य इव नन्दने 10 वर्षसहस्राणि गतानि नियतात्मनः 10 वर्षसहस्रं तु निराहारः दशाननः पूर्णे वर्षसहस्रे ते तु शिरश्च अग्नौ जुहावसः एवं वर्षसहस्राणि नव तस्य अतिचक्रमुः शिरांसि नव चापि अस्य प्रविष्टानि हुताशनम् अथ वर्षसहस्रे तु दशमं शिरः चेतुकामे दशग्रीवे प्राप्तः तत्र पितामहस्तु सुप्रीतः सार्धं देवैः उपस्थितः तव तावत् दशग्रीव प्रीतो अस्मि इति अभ्यभाषत शीघ्रं वरय धर्मज्ञ वरो यस्ते अभिकाङ्क्षितः कं ते कामं करोमि अद्य न वृथा ते परिश्रमः अत अब्रवीत् दशग्रीवः प्रहृष्टेन अन्तरात्मना प्रणम्य शिरसा देवं हर्षगद्गदया गिरा भगवन् प्राणिनां नित्यं न अन्यत्र मरणोद्भयं नास्ति मृत्युसमः शत्रुः अमरत्वम् अहं वृणे एवमुक्तः तदा ब्रह्मा दशग्रीवम् उवाचः नास्ति सर्वाः अमरत्वं ते वरम् अन्यं वृणीष्व मे एवमुक्ते तदा राम ब्रह्मणा लोककर्तृणा दशग्रीव उवाच इदं कृत अंजलिः अथ अग्रतः सुपर्ण नाग यक्षाणां दैत्य दानवरक्षसाम् अवध्यो अहं प्रजाध्यक्ष देवतानां च शाश्वत न हि चिन्ता मम अन्येषु प्राणिषु अमरपूजित तृणभूता हि ते मन्ये प्राणिनः मानुषादयः एवमुक्तः तु धर्मात्मा दशग्रीवेण रक्षसा उवाच वचनं देवः सह देवैः पितामहः भविष्यति एवमेतत् ते वचः राक्षसपुङ्गव एवमुक्त्वा तु तं राम दशग्रीवं पितामहः शृणु चापि वरो भूयः प्रीतस्य इह शुभो मम हुतानि यानि शीर्षाणि पूर्वमग्नौ त्वया अनग पुनस्तानि भविष्यन्ति तथैव तव राक्षस वितरामि इह ते सौम्य वरं च अन्यं दुरासदम् इच्छत छन्दतः तव रूपं च मनसा यथा ईप्सितम् एवं पितामह उक्तस्य दशग्रीवस्य रक्षसः अग्नौ हुतानि शीर्षाणि पुनस्तानि उत्थितानि वै एवमुक्त्वा तु तं राम दशग्रीवं पितामहः विभीषणमत उवाच वाक्यं लोकपितामहः विभीषण त्वया वत्स धर्मसंहित बुद्धिना परितुष्टो अस्मि धर्मात्मन् वरं वरय सुव्रत विभीषणः तु धर्मात्मा वचनं प्राह च अंजलिः वृतः सर्वगुणैः नित्यं चन्द्रमा रश्मिभिः यथा भगवन् कृतकृत्यो अहं यन्मे लोकगुरुः स्वयं प्रीतेन यदि दातव्यः वरो मे शृणु सुव्रत परम आपद्गतस्यापि धर्मे मम मतिः भवेत् अशिक्षितं च ब्रह्मास्त्रं भगवन् प्रतिभातु मे या मे जायते बुद्धिः येषु आश्रमेषु च सा भवतु धर्मिष्ठा तं धर्मं च पालये एष मे परम उदारः वरः परमकः मतः न हि धर्म अभिरक्तानां लोके किञ्चन दुर्लभं पुनः प्रजापतिः प्रीतः विभीषणम् उवाचः धर्मिष्ठः त्वं यथा वत्स तथा च एतद् भविष्यति यस्मात् राक्षसयोनौ तु जातस्य अमित्रनाशनः न अधर्मे जायते बुद्धिः अमरत्वं ददामि ते युक्तित्वा कुम्भकर्णाय वरं दातुम् अवस्थितं प्रजापतिं सुराः सर्वे वाक्यं प्राञ्जलयः अब्रुवन् न तावत् कुम्भकर्णाय प्रदातव्यः वरः त्वया जानीषे हि यथा लोकान् त्रासयति एष दुर्मतिः नन्दने अप्सरसः सप्त महेन्द्र अनुचरा 10 अनेन भक्षिता ब्रह्मन् ऋषयः मानुषाः तथा अलब्धवरपूर्णेन यत्कृतं राक्षसेन तो यद्येष वरलब्धः स्यात् भक्षयेत् भुवनत्रयं वरव्याजेन मोहो अस्मै दीयताम् अमितप्रभ लोकानां स्वस्ति चैवं स्यात्
व्यवेत् अस्य च सन्मतिः एवमुक्तः सुरैः ब्रह्मा अचिन्तयत् पद्मसम्भवः चिन्तिता च उत्पतस्ते अस्य पार्श्वे देवी सरस्वती प्राञ्जलिः सा तु पार्श्वस्था प्राह वाक्यं सरस्वती इयम् अस्मि आगता देव किं कार्यं करवाणि अहं प्रजापतिस्तु तां प्राप्तां प्राह वाक्यं सरस्वती वाणी त्वं राक्षसेन्द्रस्य भव वाग्देवता ईप्सिता तथा इति उक्त्वा प्रविष्टा सा प्रजापतिः अत अब्रवीत् कुम्भकर्ण महाबाहो वरं वरय यो मतः कुम्भकर्णः तु तद्वाक्यं श्रुत्वा वचनमब्रवीत् स्वप्तुं वर्षाणि अनेकानि देवदेव मम ईप्सितम् एवमस्तु इति तं च उक्त्वा प्रायाद् ब्रह्मासुरैः समं देवी सरस्वती चैव राक्षसं तं जहौ पुनः ब्रह्मणा सह देवेषु गतेषु च नभस्थलं विमुक्तो असौ सरस्वत्या स्वां सज्ञां च ततो गतः कुम्भकर्णः तु दुष्टात्मा चिन्तयामास दुःखितः ईदृशं किमिदं वाक्यं मम अद्य वदनाच्युतम् अहं व्यामोहितः देवैः इति मन्ये तदा आगतैः तव एवं लब्धवराः सर्वे भ्रातरः दीप्ततेजसः श्लेष्मातक वनं गत्वा तत्र ते न्यवसन् सुखम् इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये उत्तरकाण्डे 10 सर्गः। सीतारामाभ्यां नमः।